दशकम् 23 महालक्ष्मी अवतारम्। रम्भस्य पुत्रो महिषासुरप्राक् तीव्रैस्तपोभिर्द्रुहिणात् प्रसन्नात् अवध्यताम्बुम्बिरवाभ्य दृष्टो न मे मृतिः स्यादिति च व्यचिन्तेत्। स शिक्षुराद्यैरसुरैः समेतः शक्रादिदेवान् युधि पद्मजं च रुद्रं च विष्णुं च विजित्य नाके वसन् बलात् यज्ञहविर्जहार। चिरं वृषं दैत्यनिपीडितास्ते देवा समं पद्मज शङ्कराभ्यां हरिं समेत्यासुरदौष्ट्यमूचुः। त्वां संस्मरन् देवि मुरारिराह सुरा वयं तेन रनेदि घोरे पराजिता दैत्यवरो बलिष्ठः मत्तो भृशम्बुम्बिरवत्यभावान् न स्त्रियो युद्धविचक्षणाश्च तेजोभिरेका भवतीह नश्चेत् सैवासुरान् भीमबलान् निहन्ता यथा भवत्येतदरं तथैव सम्प्रार्थयामो वतु नो महेशी। एवं हरौ वक्तरि पद्मजातात् तेजो भवद्राजसरक्तवर्णं शिवादभूत्तामसरौभ्यवर्णं नीलप्रभं सात्विकमश्युताश्च तेजांस्य पूवन् विवितानि शक्रमुखामरेभ्यो मिषतो किलस्य संयोगतस्तान्यचिरेण मातः स्त्रीरूपमष्टादशहस्तमापुः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। तत्तु त्वमासि शुभदे महालक्ष्म्याख्या जगन्मोहनमोहनाङ्गी त्वं ह्येव भक्ताभयदानदक्षा भक्तदृहाम्बीतिकरिश्च देवी सत्यस्त्वमुच्चै च कृषेटहासं सुरा प्रहृष्टा वसुधा च कम्पे चुक्षोभसिन्धुर्गिरयो विचेलुः दैत्यश्च मत्तो महिषच्चुकोप। त्वां सुन्दरीं चारमुखात् स दैत्यो विज्ञाय कामी विससर्ज दूतं सचेश्वरीं दैत्यगुणान् प्रवक्ता त्वां नेतु कामो विफलोद्यमोऽभूत्। प्रलोभनैस्त्वामतदेव शक्तिं ज्ञात्वापि वाक्यैरनुनेतु कामः एकैकशः प्रेषयति स्म दूतान् त्वां कामिनीं कर्तुमिमे न शेकुः। अवेहि मां पुच्छविषाणहीनं भारं वहन्तं महिषं त्विभातं हिंसन्ति मां स्वार्थिजनास्त्वमेव रक्षाकरी मे शुभदे नमस्ते। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्कुचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके चरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।